यो ब्रह्माणं विदधातु पूर्वं यो वै वेदां स प्रणोति तस्मै तमदेवात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमां प्रपद्ये। निखिलभुवरनाथं शाश्वतं सुप्रसन्नं पतिविमलविशुद्धं निर्गुणं भावपुष्पै सुखमुदितसमस्तं पूजयाम्यत्मभावां विशति हृदयपद्मे सर्वसाक्षी चिदात्मां चित्स्वरूपाय नमः। ब्रह्मणे नमः, विष्णवे नमः, प्रजापतये नमो नमः। अनेन पानी पक्रेर छोड्ने अनेन पूजना खेन कर्मणा ब्रह्मा विष्णु प्रजापति प्रियता नमः। निर्विघ्नमस्तु अर्पण गर्ने। त्यसपछि ऋग्वेदादि चतुर्वेद पुरुषाय नमः। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसा परसाद तमेव विदित्वादिमृत्युवेदिनान्या पन्था विद्यते अनाय। प्रजापति जरति गर्भे अन्तर्जायमानो बहुधा विजायते। ॐ ऋग्वेदादि चतुर्वेद पुरुषाय नमो नमः। ॐ पूर्वे ऋग्वेदाय नमः। भू ऋग्वेद पुरुषाय गच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो भव। दक्षिणे यजुर्वेदाय नमः। भू यजुर्वेद पुरुषाय गच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो भव। ॐ पश्चिमे सामवेदाय नमः। भू सामवेद पुरुषाय गच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो भव। उत्तरे अथर्ववेद पुरुषाय नमः। भो अथर्ववेद पुरुषाय गच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो भव। ॐ ऋग्वेदादि चतुर्वेद पुरुषाय नमो नमः। आवाहिताः सुप्रतिरा सुप्रसन्नामृता भव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्नविधानि फलभूषान् समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। ॐ ऋग्वेदादि चतुर्वेद पुरुषाय नमः। यो ब्रह्माणं विदधातु पूर्वं यो वै वेदां स प्रणोति तस्मै तमदेवात्मा बुद्धिप्रकाशं मुमुक्षुर्वै शरणमां प्रपद्ये। निखिलभुवननाथं शाश्वतं सुप्रसन्नं तदिविमलविशुद्धं निर्गुणं भावपुष्पै सुखमुदितसमस्तं पूजयाम्यत्मभावां विशतु हृदयपद्मे सर्वसाक्षी चिदात्मा गणनाथ सरस्वती रविशुक्र बृहस्पतिं पञ्चैतां संसर नित्यं वेदवाणीं प्रवर्तयितुं ऋग्वेदादि चतुर्वेद पुरुषाय नमो नमः। आवाहितासु प्रतिजासु प्रसन्ना वरदा भव। अर्पण गर्ने। अब यसपछि रक्षविधान जनार्दनाय नमो नमः। ॐ इदं विष्णुर्विचक्रमे त्रेधानि तदे पदं समुणवशपाकं सुरेश्वां रक्षविधान जनार्दनाय नमो। रक्षोहणो भुवल्गरमिदमन्दं मल्कमुद्गिरामि यन्मे श्रेयनिमाते कृतां किरामि सुरासवर्णाजनादभिमतियजनाथ रक्षोहणो भुवल्गरमिदमन्दं मल्कमुद्गिरामि रक्षविधान जनार्दनाय नमः। भूरक्षविधान जनार्दन यगच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। आवाहनं समर्पयामि। ॐ रक्षविधान जनार्दनाय नमः। भू रक्षविधान जनार्दनः यगच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। एतानि सर्वत्रार्थे गन्धाक्षानि समर्पयामि। येन बद्धो बली राजा दानवेन्द्रो महाबल तेन तं प्रतिबध्नामि। रक्षामाचलमाचलं रक्षविधान जनार्दनाय नमः। भू रक्षविधान जनार्दनः यगच्छय तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। पूर्वे रक्षतु गोविन्दमाग्नेयं धरणीधरायामि मृगदुबाराहो नारसिंहितो न हृदय केशवो वारुणी रक्षित भाव्यं मधुसूदन उत्तरे श्रीधरो रक्षित दैशनं तु गदाधर एवं दश दुशो रक्षित वासुदेव जनार्दन एके रस शङ्खपीठे पद्ममुत्तमं वाम पार्श्वे गदा रक्षित दक्षिणे सुदर्शन उपेन्द्र पातुमाचार्य ब्राह्मण पातु माधवम्। उपविष्टां चतान् बिभ्रान् अनिरुद्ध विरक्षतु यजमानसपत्रिका पुण्डरीकाक्ष रक्षतु रक्षैनं दयस्थानं तत्सर्वं रक्षता धरि वेदमन्त्रस्य कर्तव्यं कृतं शुभ्रै सुषासभै कृतं पूर्णनिकं पूर्णं पत्न्या दक्षिणे करे येन बद्धो बलि राजा दानवेन्द्र महाबल तेन तं प्रतिबध्नामि। रक्षमाचलमाचल रक्षवन्दनाथनाय नमः। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलभूषाणि समर्पयामि, नैवेद्यान्ते आचमनीं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। येन बद्धबली राजा दानवेन्द्र महाबल तेन तं प्रतिबध्नामि रक्षामाचल माचल रक्षविदाञ्जनार्दनाय नमो नमः। अर्पण गर्ने अनेन पूजा खेन कर्मणा रक्षविदाञ्जनार्दन प्रियतान्न मम। अब त्यहाँ पूजा गरिराख्ने गणपतये नमः ओम गणपतये नमः त्यो पूजा गरिराख्ने त्यसमा ओम गणपतये नमः सूर्यनारायण देव्यै नमः शिवाय नमः विष्णवे नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वाणी हिरण्यगर्भाभ्यो नमः शची पुरन्द्राभ्यो नमः माता पितृ चरणकमलेभ्यो नमः श्री गुरु चरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवीभ्यो नमः गणपत्यादि वनस्पति पर्यन्त देवताभ्यो नमः तथा च सिंहदेव्यै नमः सिद्धदेव्यै नमः सिद्धमार्गादि देवताभ्यो नमो नमः इष्टछिमेकी देवी देवताभ्यो नमः तथा च आवाहिताः गणपत्यादि वनस्पति पर्यन्त देवताभ्यो नमो नमः। एतानि सूर्यार्थे गन्धाक्षान् समर्पयामि नानाविधान्नविधानि फलभूषान् समर्पयामि कलशाधिष्ठातृ देवताभ्यो नमो नमः गङ्गा यमुना सरस्वती नद्या स्थान तीर्थादि विषया देवताभ्यो नमः तथा च तथा अतल वितल सुतल तलातल सातल महातल पातालस्य समृदेवताभ्यो नमः भूरभुवः स्वच नमः तपसतलोकस्य समृदेवताभ्यो नमो नमः तथा च पृथिव्या तेजवायु आकाशाय नमः श्वेतज अण्डज उद्भिजराय नमः आत्मने परमात्मने जीवात्मने नमः जलचर थलचर नवचर खेचर भूमिचर रात्रिञ्चर दिवञ्चर भयञ्चराय नमः तथा च चतुर्दश भुवनस्थित सम्पूर्ण देवताभ्यो नमः गणपत्यादि वनस्पति पर्यन्त देवताभ्यो नमो नमः। आवाहनमासनं पाद्यमर्घ्यमाचमनीयं पुनराचमनीयं शुद्धोदकस्नानं गङ्गाजलं समर्पयामि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नानाविधान्यविधानि फलभूषान् समर्पयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि नमस्करोमि कलशाधिष्ठादेवता गणपत्यादि वनस्पति पर्यन्त देवताभ्यो नमः। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदाक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थि तदद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणान् देवाय तस्मै नमः। गणपत्यादि वनस्पति पर्यन्त देवताभ्यो नमो नमः। अनेन पूजनखेन कर्मणा गणपत्यादि वनस्पति पर्यन्त देवताः प्रियतान् नमः। अर्पण गर्ने यसपछि गएर सूर्यादि नवग्रहेभ्यो नमो नमः। 9वटा धुनाहरू राखेर प्रत्येकमा पूजा गर्नु होला। एउटामा पूजा गर्नुहोस् रातो अक्षता रातो पुष्पहरूले। ओम सूर्य पिङ्गलाभ्यां नमो नमः। ओम आग्रणेन रजसा वर्धमानो निवेशयन्नामर्त्यमर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि वसनं सूर्य पिङ्गलाभ्यां नमः। भो सूर्य पिङ्गला य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभव सुप्रसन्नो वरदभव। आवाहनं समर्पयामि आसनं समर्पयामि पादयोपाद्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि पुनराचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि गङ्गाजलं समर्पयामि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नानाविधान्यविधानि फलभूषान् समर्पयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि नमस्करोमि। ओम सूर्यपिङ्गलाभ्यां नमो नमः। दधीशां जवा कुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापाग्नं प्रणमामि दिवाकरं। सूर्यपिङ्गलाभ्यां नमः। अनेन पानी पक्रेर छोड्ने अनेन पूजना केन कर्मणा सूर्यपिङ्गला प्रियतान्न मम। अर्पण गर्ने त्यसपछि अर्को उसमा अर्को पात्रमा सेतो पुष्प थियो सेतो अक्षताले पूजा गर्ने। चन्द्रमा मङ्गलाभ्यां नमो नमः। इमं देवासपत्रं श्रुवतमते सीताय मते ज्येष्ठाय मते जाम राजाय मम मुखिपुत्राय कुमाराय सुषमाकां ब्रह्मणानागुं राजां चन्द्रमङ्गलाभ्यां नमः। भूचन्द्रमङ्गलाय गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभव सुप्रसन्नो वरदभव। आवाहनम् आसनं पाद्यमर्घ्यमाचमनीयं पुनराचमनीयं शुद्धोदकस्नानं गङ्गाजलं समर्पयामि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नानाविधान्यविधानि फलभूषान् समर्पयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि नमस्करोमि। चन्द्रमङ्गलाभ्यां नमो नमः। ॐ दधिशङ्खतुषाराभं क्षीरोधारणमसम्भवं ज्योत्स्नापतिं निशानाथं सोमम् आवाहयामि। ॐ चन्द्रमङ्गलाभ्यां नमः। अनेन पानी पक्रेर छोड्ने अनेन पूजनखेन कर्मणा चन्द्रमङ्गला प्रियतान् नमः। निर्विघ्नमस्तु। आवाहिता सुप्रसा सुप्रसन्ना वरदा भव। अर्पण गर्ने त्यसपछि गएर रातो अक्षता रातो पुष्पले पूजन गर्ने अर्को पात्रमा ओम भौम भ्रामरीभ्यां नमो नमः। ओम अग्निमूर्धा दिव ककुत्पति पृथिव्यां अपागुं रेतागुं सिजिन्वति। ओम भौम भ्रामरीभ्यां नमः। भू। ॐ रामरी य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभाव सुप्रसन्नो वरदभाव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, तथा च ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपम् आघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। ॐ धरणी गर्भसम्भूतं विद्युत्तेजसमप्रभं कुमारं शक्त्यस्तं च मङ्गलं प्रणमाम्यहम्। ॐ भौं भ्रामरीभ्यां नमो नमः। अब पानी पक्रेर छोड्ने अनेन पूजा केन कर्मणा भौं भ्रामरी प्रियतान्न मम अर्पण गर्ने। यसपछि गएर अर्को पात्रमा पहेँलो पुष्प पहेँलो अक्षताले पूजन गर्ने। ओम उद्बुधस्याग्नये प्रतिजा गृहीत्वा मिष्टा पूर्तेशगुं शेषामञ्च अस्मिन् तरस्मिन् यजमानसि तत ओम बुधभद्रिकाभ्यां नमः। बुधभद्रिका य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभाव सुप्रसन्नो वरदभाव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, तथा च नमस्करोमि। ॐ बुधा भद्रिकाभ्यां नमः। प्रियङ्गुकलिका भासं रूपेण प्रतिमं बुधं सौम्यं सौम्यं गुणोपेतं तं बुधं प्रणमाम्यहं। बुधभद्रिकाभ्यां नमो नमः। अनेन पुष्पार्पण गरेर अनेन पूजन केन कर्मणा बुधभद्रिका प्रियतान्न मम। अब अर्पण गर्ने। यसपछि अर्को पात्रमा पहेँलो पुष्प पहेँलो अक्षताले पूजा गर्ने। ओम बुध गुरुधान्याभ्यां नमः। ओम बृहस्पति अति अतर्ज्वादिवादिगणस्यादिवसवसरितसूत्रणं बृहस्पते त्वैखते योनिर्बृहस्पते त्वा। ओम गुरुधान्याभ्यां नमः। भो गुरुधान्या य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। ॐ गुरुधान्याभ्यां नमो नमः। देवानां च मुनीनां च गुरुकाञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। गुरुधान्याभ्यां नमः। अनेन पूजनाखेन कर्मणा गुरुधान्या प्रियतान्न मम। अर्पण गर्ने। यसपछि सेता पुष्पहरू र सेतो अक्षरहरूले पूजन गर्ने। ॐ सुकृषिताभ्यां नमो नमः। ॐ अन्नात्परि सुतो रसमणं क्षेत्रं पयसोम प्रजापति ऋतेन सत्यमिन्द्रियं विपानकं शुक्रमन्धस इन्द्रसिन्द्रमृतं पयोमृतमदों सुकृषिताभ्यां नमः। भो सुकृषिता य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभाव सुप्रसन्नो वरदो भव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। सुकृषिताभ्यां नमो नमः। हिमकुन्दं मृडालाभां दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। गोक्षीरो फटिको वर्ण शुक्रो नाम महाग्रह असुराणां गुरुर्योऽस्ति सुकृशान्तिदातु मे। सुकृषिताभ्यां नमो नमः। अनेन पूजनाखेन कर्मणा सुकृषिता प्रियतान्न मम। अर्पण गर्ने। यसपछि गएर नीलो पुष्पहरू राखेर तिलले पूजा गर्ने। सन्नो देवीरविष्टया आपो भवन्तु पितये संयौरवि सवन्तु नः। शनिउल्काभ्यां नमः। भू शनिउल्का य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं श्रुतिर्भव सुप्रसन्नो वरदो भव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, तथा च नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनिउल्काभ्यां नमो नमः। अनेन पूजनाखेन कर्मणा शनिउल्का प्रियतां नमः। तथा च अर्को पात्रमा दुबो राखेर तिलले पूजा गर्ने। राहु सङ्कटाव्यान्नमुर्वा कयानश्चित्रावदुति सदावृत कयसशिष्टयावृतां राहु सङ्कटाव्यान्नमा भौ राहु सङ्कटा य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभव सुप्रसन्नो वरदभावाम्। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयो पाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलभूषाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। राहु सङ्कटाभ्यां नमो नमः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं शिमिकागर्भसम्भूतं तं राहु प्रणमाम्यहम्। ॐ राहु सङ्कटाभ्यां नमः। अनेन पूजनखेन कर्मणा राहु सङ्कटा प्रीयतां नमः। निर्विघ्नमस्तु आवाहिता सुपुरुषा सुप्रसन्ना वरदा भव। राहु सङ्कटाभ्यां नमो नमः। अर्पण गर्ने। यसपछि गएर ध्वाँसे फुलहरू राखेर जौले पूजा गर्ने। ओम केतं गृह्णन् केतवे पेशो मरिया अपेशसे समुखद्विजाता। ओम केतु विकटाभ्यां नमः। भो केतु विकटाय गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरभव सुप्रसन्नो वरदो भव। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयो पाद्यं समर्पयामि, हस्तयो अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। केतुविकटाभ्यां नमो नमः। पलाश धूम्रसं काशं तारकग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। ग्रह नक्षत्रजा पीडा तस्कराग्निसमुद्भवा ता सर्वा प्रशमं यन्तु प्रसिदन्तु नवग्रहा। सूर्यादिनवग्रहेभ्यो नमो नमः। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरु शुक्र शनि राहु केतवः सर्वे ग्रह शान्तिकरा भवन्तु। सूर्य सौर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलं सद्बुद्धि सबुधं गुरु सगुरुतां शुक्रं सुखं शं शनिं राहु बाहुबलं करोतु सतं केतुकुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु मम ते सर्वेऽनुकूला ग्रहा। ॐ सूर्यादिनवग्रहेभ्यो नमो नमः। अनया पूजया आवाहिता सूर्यादिनवग्रहा सुप्रतिष्ठिता सुप्रसन्ना वरदा भवन्तु। अब त्यसमै रातो सेतो पहेँलो अक्षता तिलजौहरू पनि राखेर पुष्पहरू पनि रातो सेतो पहेँलो पुष्पहरू पनि राखेर विविध पुष्पहरूले पूजन गरिराख्ने। ओम सूर्यादिनवग्रह सह अधिदेवताभ्यां नमः। ओम प्रत्यय नमः। ओम दशदिक्पालेभ्यो नमः। पंचलोकपालेभ्यो नमः। चतुष्षष्टि योगिन्यै नमः। ओम दिव्ययोगाय नमः। महायोगाय नमः। सिद्धयोगाय नमः। माहेश्वर्यै नमः। ओम कंकाल्यै नमः। रौद्रवेताल्यै नमः। ओंकारे नमः। ऊर्ध्वकेश्यै नमः। विरूपाक्षै नमः। शुष्काङ्गै नमः। नरभुजिन्यै नमः। फट्कार्यै नमः। वीरभद्राय नमः। धूम्राक्षै नमः। कलहप्रियायै नमः। रक्ताक्षै नमः। राक्षसै नमः। रक्तसेन राक्षसै नमो नमः। ओम दिव्यागण महाविष्णुदेवमाश्वर्य कंकाले रौद्रवेतालय ओंकारे उदकेशे विरूपाक्षे शुष्काङ्गै नमः। नरभुजिन्यै नमः। फट्कार्यै नमः। वीरभद्राय नमः। धूम्राक्षै नमः। कलहप्रियाय नमः। रक्तसेन राक्षसै नमः। राक्षसै नमः। घोराय नमः। विश्वरूपाय नमः। भयङ्करे नमः। कामाक्षै नमः। उग्रचण्डाय नमः। भीषणाय नमः। त्रिपुरान्तकाय नमः। वीरकुमारिकाय नमः। चण्डै नमः। वाराही नमः। मुण्डधारिण्यै नमः। भैरवे नमः। अस्तिन्यै नमः। क्रोधदुर्मुख्यै नमः। प्रेतवाहिन्यै नमः। खड्वाङ्गदिगणभटाय नमः। मालते नमः। मन्त्रयोगिन्यै नमः। अस्तिन्यै नमः। चक्रिण्यै नमः। ग्रहाय नमः। भुवनेश्वरी नमः। कण्टके नमः। कारके नमः। शुभ्राय नमः। क्रियाय नमः। दूते नमः। करालिन्यै नमः। शङ्खिन्यै नमः। पद्मिन्यै नमः। चिराय नमः। असन्धाय नमः। प्रहारिण्यै नमः। लक्ष्मी नमः। कामुक्यै नमः। लोलाय नमः। काकदिष्टे नमः। अधोमुख्यै नमः। दुर्जटे नमः। मालिन्यै नमः। घोराय नमः। कपालिन्यै नमः। विषभोजिन्यै नमः। चतुष्षष्टि योगिनीभ्यो नमो नमः। गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना स्वदा स्वाहा मातरो लोकमात्र धृति पुष्टि तदा तुष्टि आत्मन कुलदेवता गणेशेन धिक एतत् वृद्धा पूज्यौष षोडशं षोडशमातृकाभ्यां नमो नमः। तथा च सप्तकृतमातृकाभ्यां नमः। राजलक्ष्मी नमः। अखण्डलक्ष्मी नमः। धनलक्ष्मी नमः। ऐश्वर्यलक्ष्मी नमः। अणिमादि अष्टसिद्धिदात्रे नमः। अष्टसिद्धि नवनिदात्रे नमः। राजराजेश्वरी नमः। महामाय नमः। शक्तै नमः। एतानि सुरार्थे गन्धाक्षरान् समर्पयामि। आवाहिताः ओम अधिदेवता प्रत्यादेवता तस्दिक्पाल पञ्चलोकपाल चतुष्षष्टि योगिन्यै नमो नमः। सप्तकृतमातृकाः तथा च षोडशमातृकाभ्यां नमः। आवाहनं समर्पयामि, आसनं समर्पयामि, पादयोपाद्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्यविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि दीपं दर्शयामि नमस्करोमि। यदा ईशं चिरं देवा सप्तकल्पान्तजीविषु तदुस्तेन षष्टत्वजीवेम शरदं शतं सत्यानि पञ्चभूतानि विनाशरहितानि च अविनाशः तद्वत् जीवेम शरदं शतं दीर्घनागानगानद्यूनन्त सप्तार्णवदिश अनन्तेन षष्टत्वजीवेम शरदं शतम्। ओम अधिदेवता प्रत्याधिदेवता दशैकपाल पञ्चलोकपाल चतुष्षष्टि योगिनी षोडश मातृका सप्तघृत मातृका प्रियतान् अर्पण गरौँ। यसपछि ओम भवानी शंकर रुद्राय नमः सामसा शिवाय नमः। भगवान शंकरको पूजन सुरु गरौँ। अरे ओम श्वेताक्षत श्वेत पुष्पाणि समर्पयित ओम भवानी शंकर रुद्राय नमो नमः। हरि ओम नमस्ते रुद्रमन्यभूतो दैघवे नमः बाहुभ्यां मुतते नमः जाते रुद्रशिवा तनुरघूरा पावकाशिनी तया न सन्वासन्दमया गिरिसन्दा विचाकशी यामि गुं गिरिसन्तास्ते विवर्गस्तवे शिवाङ्गिरिदताङ्गुरुमाहि गुंषि पुरुगं जगत् शिवेन वदसा त्वां गिरिशा च वदामसि यथा नः सर्वमि जगत् यक्ष्मगुं सुमनासत् अद्य भूचतदिवक्ता प्रथमो दैव्यो विकक ऐं सर्वाण्यं मयन्त सर्वाश जातु धान्यो धराजी पराशुभा असौ जस्ताम्रो अरुणौ तव ब्रूषु मङ्गला झी चैनगुं रुद्रा अवितो दिक्षुषिताः सहस्रशो वैखागुहेट इमये असौ जो वसर्पति नीलग्रीवो विलोहिता उतैनङ्गोपादिसन्नदिसन्नुदारः सतिष्ठो मृडयातिना नमस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अधो जय असत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु भयूरात्मूर्जां हस्तैकवः पराता भगभूभव बीजधनुकप्रदिनो विशाल्यो बाणमा उत अनिशन्यसजाइकवा भुरशनिकङ्गति जाते तिरिमेटुषमस्ते बभूवते धनुतयास्मान् विशतस्तमलक्ष्म्या परिभुजा परिते धन्वनो हेतिरस्मान् विणक्तु विशता अथो जैकुतिस्तवारे अस्मिन्निदेहितम् अवतत धनुटगुं सहस्राक्ष सते खुदे निशिष्य शल्याना मुखा शिभूना सुमना भव नमस्तायुधाय तताय धृष्णवे युवाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानव महान्तमुतमानो अर्वकां मानौक्षन्तमुत मानौक्षितं मानोपधी पितरं मोत मातरं मानः प्रियस्तन्वोरुरीरिघां मानस्तोकेतनये मानायुखिमानो गोकुमानो अश्वघोरीरिघा मानो वीरानुद्रभाविनो बधिरेहा भिक्मन्त सतमित्वा हवामहे। ॐ कलविकरणाय नमः ॐ बलविकरणाय नमः ॐ बलाय नमः बलप्रमथनाय नमः ॐ नमोन्मनाय नमः ॐ अघोरीभ्यो नमः ॐ धघोरीभ्यो नमः ॐ घोरघोरतरेभ्यो नमः सर्वेभ्यो सर्वेभ्यो नमः नमस्तु अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। भवानी शंकर रुद्राय नमः शिवाय नमः उमामहेश्वराभ्यां नमः गौरीशंकराभ्यां नमः। आवाहनं समर्पयामि आसनं समर्पयामि पादयोपाद्यं समर्पयामि हस्ते अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि पुनराचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि गङ्गाजलं समर्पयामि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नानाविधान्यविधानि फलपुष्पाणि समर्पयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणा द्रव्यं समर्पयामि तथा च घृतपाचितानि नैवेद्यानि स नैवेदयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि तथा च गन्धं समर्पयामि बिल्लपत्राणि समर्पयामि नानापरिमलद्रव्याणि समर्पयामि वस्त्रं समर्पयामि उपवस्त्रं समर्पयामि तथा च नानाविधान्यविधानि फलपुष्पाणि समर्पयामि स्नानीयं जलं समर्पयामि भवानी शंकर रुद्राय नमो नमः। तथा च नैवेद्यं नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि नमस्करोमि भवानी शंकर रुद्राय नमो नमः। वन्दे देवमुमापतिं सुरगुरु वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियां वन्दे भक्तजनाश्रयं च वरदां वन्दे शिवं शङ्करं पशुपतिं द्युपतिं धरणिं पतिं भुजगलोकपतिं च सतीं पतिं प्रणतभक्तजनार्तिहरं परां भजतरे मनुजा गिरिजापतिं नमामि समीशान निर्वाण रूपां विभुं व्यापकं ब्रह्मवेदस्वरूपम्। निजम् अजं निर्गुणं निर्विकल्पं निरियां चिदाकारमाकाशवासं भजेऽहं सानन्दमानन्दवने वसन्तम् आनन्दकन्दं मत पापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। ॐ कीर्तिमुखाय नमः, सद्योजाताय नमः। ॐ नमो भगवते उमामहेश्वराभ्यां नमो नमः। सायुधा सवाना सपरिवाराय नमः। आवाहिता सुप्रतिष्ठिता सुप्रसन्ना वरदा भव। अर्पण गरौँ, त्यसपछि जलार्पण गरौँ। हरे ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्ष्यमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पतिवेधनं उर्वारुकमिव बन्धनान् दितो मुक्ष्यमामुतः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्ष्यमामृतात्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनान् दितो मुक्ष्यमामुतः। ॐ भवानी शङ्कर रुद्राय नमो नमः। अनेन पूजनाखेन कर्मणा भवानी शङ्कर रुद्र प्रियता नमः। तथा च रातो पुष्प रातो अक्षताहरूले पूजन सुरु गरौँ। हरि ओम देवीर्द्वारा इन्द्रगुं सङ्गाते बीजबीजः मन्नवर्धयन्नावसेन तरुणेन कुमारेण चमीवता पार्वाणगुं रेणुककाटनुदन्तां वसुवने वसुधेयस्य वेन्तुजजा। ॐ श्रीमहाकाली श्रीमहालक्ष्मी श्रीमहासरस्वती त्रिगुणात्मिका जगज्जननी दुर्गादेव्यै नमो नमः। ॐ ऐं महाकाल्यै नमः। ॐ ह्रीं महालक्ष्मी नमः। ॐ क्लीं महासरस्वती नमो नमः। ॐ प्रथमं शैलपुत्र्यै नमः। एतानि षोडशार्थे गन्धाक्षराणि समर्पयामि। ॐ द्वितीयं ब्रह्मचारिण्यै नमः। एतानि सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। तृतीयं चन्द्रघण्टायै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। चतुर्थं कुष्माण्डायै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। पञ्चमस्कन्दमातायै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। ॐ षष्ठं कात्यायन्यै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। ॐ सप्तमं कालरात्र्यै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। ॐ अष्टमं महागौर्यै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। ॐ नवमं सिद्धात्र्यै नमः। एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। ॐ नवदुर्गादेव्यै नमो नमः। ॐ तथा च प्रथमम् ॐ एतानि सर्वोपचारार्थे गन्धाक्षराणि समर्पयामि। नानाविधान्यविधानि फलभूषान् समर्पयामि। तथा च प्रथमावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम द्वितीयावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम तृतीयावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम चतुर्थावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम पञ्चमावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम षष्ठमावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम सप्तमावरणदेवतावे नमः एतानि सर्वोपचारार्थे गन्धाक्षरान् समर्पयामि। ओम अष्टमावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम नवमावरणदेवतावे नमः एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। ओम चण्ड भैरवाय नमः, ओम क्रोध भैरवाय नमः, ओम उन्मत्त भैरवाय नमः, ओम भीषण भैरवाय नमः, ओम कपाल भैरवाय नमः, ओम काल भैरवाय नमः, ओम पट्टुक भैरवाय नमः, ओम संहार भैरवाय नमः, ओम रुरु भैरवाय नमः, ओम भैरव्यै नमः, ओम सिंहाय नमः, ओम महिषाय नमः, ओम खड्गाय नमः, ओम दण्डाय नमः, ओम पाशाय नमः, ओम अंकुशाय नमः, ओम गदायै नमः, ओम त्रिशूलाय नमः, ओम अष्टदशभुजाय नमः, ओम दशाननाय नमः, ओम ब्राह्म्यै नमः, ओम माहेश्वरी नमः, ओम कौमारी नमः, ओम वैष्णव्यै नमः, स्कन्दमाताय नमः, ओम अपराजिताय नमः, धनदाय नमः, इन्द्राक्षै नमः, कमलवासिन्यै नमः, मा अष्टमहाविद्यायै नमो नमः। एतानि सुजार्थे गन्धाक्षरान् समर्पयामि। श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती त्रिगुणात्मिका जगज्जननी अम्बायै नमः, दुर्गादेव्यै नमो नमः। आवाहिता भव आवाहनं समर्पयामि, आसनं समर्पयामि, पाशायिता समानसपरिवाराय नमः, पादयोपाध्यं समर्पयामि, हस्ते अर्घ्यं समर्पयामि, मुखे आचमनीयं समर्पयामि, पुनराचमनीयं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, गङ्गाजलं समर्पयामि, दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि, नानाविधान्नविधानि फलपुष्पाणि समर्पयामि, नैवेद्यान्ते आचमनीयं जलं समर्पयामि, ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, नानापरिमलद्रव्याणि समर्पयामि, वस्त्रं समर्पयामि, उपवस्त्रं समर्पयामि, तथा च ऋतुफलं समर्पयामि, घृतपाचितानि फलनैवेद्यानि समर्पयामि, तथा च नैवेद्यान्ते आचमनीयं जलं समर्पयामि, सिन्दूरादि हरिद्रादि सौभाग्यवस्तूनि समर्पयामि। ओम दुर्गादेव्यै नमो नमः। तथा च धूपमाघ्रापयामि, दीपं दर्शयामि, नमस्करोमि। ओम दुर्गादेव्यै नमो नमः। दिव्याहति तत्र महासुरेन्द्रे सेन्द्रासुरावान्य पुरोगमस्तं कात्यायनी तुष्टुपुरीष्टलाभां विकासि भक्त्राज विकासिताशा देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वामीश्वरी देवी चराचरस्य सृष्टौ या सर्गरूपा जगदवनविधौ पालनीया च रौद्री संहारे चापि यस्य जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मत्यमाथो तदनु भगवती वैखरी वर्णरूपा शाश्वद्वाचां प्रसन्ना विधिहरिगिरिशारादितालं करोतु। या माया शिवकेशवादिजननी या वै जगन्मोहिनी या पञ्चप्रणवाधिरेपनलिनी या चित्कलामालिनी या ब्रह्मादिपिपीलिकान्ततनुषा प्रीता जगत्साक्षिणी सा माया परदेवता भगवती श्रीराजराजेश्वरी। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नपद्मकरकुण्डलहारभूषां दिव्याय धूर्जितसुनीलसहस्रहस्तां रक्तोत्पलावचरणां भवती परेशाम्। प्रातर्भजामि भजितामविलासदात्रीं दात्रीं समस्तजगतां दुरितापहन्तीं संसारबन्धनविमोचनहेतुभूतां माया परं समधिगाम्य परस्य विष्णो। ओम श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती त्रिगुणात्मिका जगज्जननी दुर्गा देवी प्रियतान्न मम। दुर्गा दुर्गा दिशमनि दुर्गा पद्मी निवारिणी दुर्गा मत्स्यदिनी दुर्गा साधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गा नियंत्री दुर्गमापः दुर्गमज्ञानदा दुर्गा दैत्यलकतवारणा दुर्गमा दुर्गमा लोका दुर्गमात्मा स्वरूपिणी दुर्गा मार्गपदा दुर्गमविद्या दुर्गमासिदा दुर्गमगी दुर्गमाता दुर्गमया दुर्गमेश्वरी दुर्गा भीमा दुर्गभामा दुर्गभा दुर्गाणी नावलिमेरास्तु दुर्गा ममानवा भवेत् सर्वभयान्मुक्तो भविष्यन्ति न संशयं। दुर्गादेव्यै नमो नमः। अनेन पूजनाख्येन कर्मणा श्री महाकाली श्री महालक्ष्मी श्री महासरस्वती त्रिगुणात्मिका जगज्जननी दुर्गा देवी प्रियतान्नमः। तथा च ओम यज्ञपुरुषाय नमः। भूयज्ञपुरुषाय गच्छ तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। ओम यज्ञपुरुषाय नमः। ओम जन्येन जन्यमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्ते अनाकं महिमानः सचन्त तत्र पूर्वीषाध्याः सन्ति देवा। ओम यज्ञपुरुषाय नमः। ओम अग्नये नमः। जातवेदसे नमः। हुतासनाय नमः। पावकाय नमः। वैश्वानराय नमः। ओम वैश्वानरो न उतया अपरात उपरात अग्निरुक्तेन वाहसा। उपयाम गृहीतोषि वैश्वानराय त्वैकते योनिर्वैश्वानरात ॐ यज्ञपुरुषाय नमः भो यज्ञपुरुष य गच्छ य तिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरदो भव। ॐ यज्ञपुरुषाय नमः आवाहनं समर्पयामि आसनं समर्पयामि पादयोपाद्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि पुनराचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि गङ्गाजलं समर्पयामि नानाविधान् नैवेद्यानि फलभूषाणि समर्पयामि। ॐ अग्नये नमः जातविदेशे नमः उतासनाय नमः पावकाय नमः वैश्वानराय नमः यज्ञपुरुषाय नमः आवाहिता भव आवाहनम् आसनं पाद्यम् अर्घ्यम् आचमनीयं पुनराचमनीयं शुद्धोदकस्नानं गङ्गाजलं समर्पयामि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नानाविधान्यविधानि फलभूषाणि समर्पयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपम् आघ्रापयामि दीपं दर्शयामि नमस्करोमि। ॐ यज्ञपुरुषाय नमो नमः अग्नये नमः ॐ वैश्वानराय नमः पौष्टिके बलवर्धनां वैश्वानराय नमो नमः तथा च सुप्रतिष्ठिता सुप्रसन्ना वरदा भव नमोऽस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ॐ यज्ञपुरुषाय नमः वैश्वानराय नमो नमः। अनेन पूजनाखेन कर्मणा यज्ञपुरुषप्रियतान् मम अर्पण गर्ने। यसपछि गएर फेरि अब उठेर वरिपरि सबैतिर पूजा गर्नु ल। हरे ओम औदुम्बर चक्राय नमः ॐ कुमुद चक्राय नमः ॐ वटवृक्षाय नमः कल्पतरवे नमः ॐ कल्पतरवे नमः ॐ तथा च वंशभाज्यै नमः कदलीस्तम्भाय नमः सुभद्रतोरणाय नमः सुधीरतोरणाय नमः सुकर्मतोरणाय नमः तथा च सर्वबन्धनादिषु तिथिषु नमो नमः तथा च गङ्गायै नमः यमुनायै नमः गोदावर्यै नमः ताम मसिना मसिना कलशहरूमा पनि पूजन गर्ने गङ्गायै नमः यमुनायै नमः गोदावरी नमः ताम्रपर्णे नमः ताप्तै नमः अलकानन्दायै नमः भागीरथ्यै नमः गङ्गा यमुना सरस्वती नद्यादि देवताभ्य नमो नमः तथा च सम्पूर्णतीर्थदेवताभ्य नमः। जे तीर्थानि प्रचरन्ति शिखास्तानि खङ्गेण ते खागुं सहस्रयो जने वदन्मानि तन्मसि सम्पूर्णतीर्थदेवताभ्य नमो नमः तथा च सप्तसागरेभ्यो नमः अष्टकुलपर्वतेभ्यो नमः पृथिवी अप्तेज वायु आकाशाय नमः अतल वितल सुतल तलातल सातल महातल पातलस्य सम्पूर्णदेवताभ्य नमः तथा च भूर भुव स्व जन मह तपसत्यलोकस्य सम्पूर्णदेवताभ्य नमो नमः तथा च ॐ यज्ञादिशादि सम्पूर्णदेवताभ्य नमो नमः रक्तपतकाय नमः पीतपतकाय नमः श्वेतपतकाय नमः हरितपतकाय नमः तथा च कृष्णपतकाय नमः तत्तत् अधिष्ठातृदेवताभ्य नमो नमः। ॐ इन्द्राय सवज्राय नमः यमाय सदण्डाय नमः वरुणाय सपाशाय नमः अग्नये सशक्तिकाय नमः। एतानि सुरार्थे गन्धाक्षान् समर्पयामि तथा च हनुमते नमः ॐ विश्वक्षेनाय नमः ॐ गरुडाय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि व्यासादिशादि सम्पूर्ण आवाहित देवताभ्यां नमो नमः तीर्थादि नद्यादि स्थानादि तीर्थादि विषा देवताभ्यां नमः तथा च अष्टविंशति नक्षत्रेभ्यो नमः द्वादश राशिभ्यो नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि ॐ कुबेराय नमः ॐ कल्पतरवे नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि ॐ वास्तुपुरुषाय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि चतुर्दश भुवन स्थिता सम्पूर्ण देवताभ्यां नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि सूर्यचन्द्रमसि नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि ॐ अग्निर्देवताः वातो देवता सूर्यो देवता चन्द्रमा देवता वशभो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवता इन्द्रो देवता वरुणो देवता द्वादश देवीभ्यो नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि तथा च सर्वतो भद्रमण्डपाय नमः। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राथिरैरङ्गैस्तुष्टुवागुंसस्तनोभिर्व्यसेमहि देव हितं जदायो सर्वतो भद्रमण्डपाय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि तथा च सम्पूर्ण ऋषिवृन्देभ्यो नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि ज्ञानाय नमः वैराग्याय नमः भक्त्यै नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि अज्ञानाय नमः अनैश्वर्याय नमः अभक्ताय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि तथा च सुखदेवाय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि परीक्षिताय नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि श्रीभागवतभक्तेभ्यो नमः। एतानि सुरार्थे गन्धाक्षानि समर्पयामि तथा च गाणपत्येभ्यो नमः शाक्तेभ्यः सौर्येभ्यो नमः शाक्तेभ्यो नमः तथा च शैवेभ्यो नमः वैष्णवेभ्यो नमः सम्पूर्ण भागवतभक्तेभ्यो नमो नमः। एतानि सुरार्थे गन्धाक्षराणि समर्पयामि। आवाहितासु प्रजासु प्रसन्ना वरदा भव। नानाविधान्यविधानि फलभूषान् समर्पयामि। सम्पूर्ण ऋषिवृन्देभ्यो नमो नमः। प्रह्लाद नारद पराशर पुण्डरीका व्यासां हरीश शुक शौनक भीष्मदाल्भ्यां रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मां परमभागवतं स्मरामि। एतान् सुरार्थे गन्धाक्षरान् समर्पयामि। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। नद्यादिदेवता तीर्थादिदेवता विश्वेशाय देवता वै नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवीभ्यो नमो नमः। अर्पण गरौँ। अब गणपति पाँच दुईटा राखेर पूजन गरौँ। गणपति पाञ्चजनेभ्यो नमः, सूर्य पाञ्चजनेभ्यो नमः, देवी पाञ्चजनेभ्यो नमः, शिव पाञ्चजनेभ्यो नमः, विष्णु पाञ्चजन देवताभ्यो नमो नमः। सम्पूर्ण पाञ्चजन देवता यगच्छ यतिष्ठ यावत् पूजां करोमि तावतं सुभव आवाहनमासनं पाद्यमार्गमाचमनीयं पुनराचमनीयं शुद्धोदकस्नानं गङ्गाजलं समर्पयामि। नानाविधान्यविधानि फलपुष्पाणि समर्पयामि। ॐ गणपति पाञ्चजन सूर्य पाञ्चजन देवी पाञ्चजन शिव पाञ्चजन विष्णु पाञ्चजनेभ्यो नमो नमः। अनेन पूजन कर्मणा सम्पूर्ण पाञ्चजन देवता प्रियता मम तथा च गृहाधिपति कुलदेवताभ्यो नमो नमः। सेतो अक्षरहरूले गृहाधिपति कुलदेवताभ्यो नमः। भूकुलदेवता यगच्छ यतिष्ठ यावत् पूजां करोमि तावतं सुस्थिरो भव सुप्रसन्नो वरद भव। कुलदेवताभ्यो नमः। एतानि सुरार्थे गन्धाक्षरान् समर्पयामि। आवाहनं समर्पयामि। आसनं समर्पयामि। पादयोपाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। पुनराचमनीयं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। गङ्गाजलं समर्पयामि। दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि। नानाविधान्यविधानि फलभूषान् समर्पयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि। धूपम् आघ्रापयामि। दीपं दर्शयामि। नमस्करोमि। कुलदेवताभ्यो नमो नमः। वास्तुपुरुषाय नमः। तुलसीदामोदराभ्यो नमः। गोष्ठादिमहारुद्रदेवताभ्यो नमः। इष्टछिमिकी देवताभ्यो नमो नमः। सकलगुणार्थे गन्धाक्षराणि समर्पयामि। तथा च नानाविधान्यविधानि फलपुष्पाणि समर्पयामि। अनेन पूजनाख्येन कर्मणा गृहाधिपति पाञ्च देवता कुलदेवता प्रियता नमः। इष्टछिमिक्यादि देवताः प्रियता नमः। भैरव भैरव्यै नमः। तथा च स्थानविषादि अधिदेवताभ्यो नमो नमः। तथा च क्षेत्रपालाय नमः। अर्पण गरौँ। SRIYAP identified by एउटा जुन राखेर मुनि बत्ती बालौँ। मुनिपट्टि बत्ती बालौँ, पूजन गरौँ। ल दुनो राखौँ, पूजा गरौँ। अस्मत्कुले प्रेततमापन्नेभ्यो मोक्षकामेभ्यो पितृगणेभ्यो नमो नमः। अस्मत्कुले प्रेततमापन्नेभ्यो मोक्षकामेभ्यो पितृगणेभ्यो नमः। अस्मत्कुले प्रेततमापन्नेभ्यो अपगतिभूतेभ्यो पितृगणेभ्यो मोक्षकामेभ्यो नमः। तथा च प्रेता जयता नर इन्द्रो वा सर्वकृतो उग्रा वसन्तु भावना दिखा चता सता सोदासेन मरुता परेखाम वेस्तिन ओजसा स्पर्धमाना ताङ्गु हततमसाः प्रवृत्तिन तथापि अन्य अन्यन्य जानन्नः। एतानि सुरार्थे गन्धाक्षराणि समर्पयामि। अर्पण गरौँ। पञ्चोपचार आदि चढाएर अर्पण गर्ने, आचमन गर्ने। आचमन गर्नुहोस्। ल अब आउनुहोस्। ओम एउटा माने दुनो राख्नुहोस्, त्यहाँदेखि तिलले पूजा गर्नुपर्छ। ल हरे ओम। ओम नमो भगवते वासुदेवाय नमः। ओम पुराण पुरुषोत्तमाय नमः पुरुषोत्तम मासादिशा देवताभ्यो नमः राधा कृष्णाभ्यां नमो नमः। तथा च ओम विष्णवे नमः ओम अच्युताय नमः पुराण पुरुषोत्तमाय नमः ओम विष्णवे नमः ओम अच्युताय नमः ओम दामोदराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम गोपेशाय नमः ओम गोपीजनवल्लभाय नमः ओम शेषभोगपर्यङ्काय नमः ओम गरुडवाहनाय नमः ओम अजाय नमः ओम पीतवाससे नमः ओम वासुदेवाय नमः ओम सङ्कर्षणाय नमः ओम प्रद्युम्नाय नमः ओम हयग्रीवाय नमः ओम मत्स्यस्वरूप मत्स्य अवताराय नमः कूर्मावताराय नमः नृसिंहावताराय नमः वामनावताराय नमः रामावताराय नमः बलरामावताराय नमः परशुरामावताराय नमः राधाकृष्णाभ्यां नमो नमः। तथा च बुद्ध विद्यावताराय नमः कल्कीवताराय नमो नमः। ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय नमः। एतानि सुजार्थे गन्धाक्षान् समर्पयामि सायुधा सवान सपरिवाराय नमः। ओम जयाय नमः ओम विजयाय नमः ओम पुण्यशीलाय नमः सुशीलाय ओम बलाय नमः ओम प्रबलाय नमः ओम लक्ष्म्यै नमः ओम रामलक्ष्मण सीता हनुमतसहिताय नमः ओम राधाकृष्णाभ्यां नमो नमः ओम क्षीरसागराय नमः शङ्खचक्रगदा पद्माय नमः ओम वनमालाय नमः ओम किरीटाय नमः ओम कुण्डलाय नमः ओम पीतवा नमः ओम कौस्तुभाय नमः ओम एतानि सुजार्थे गन्धाक्षान् समर्पयामि ओम शेषाय नमः तथा च गरुडाय नमः विश्वक्षेणाय नमः ओम नमो भगवते वासुदेवाय नमो नमः पुराणपुरुषोत्तमाय नमः लक्ष्मीनारायणाभ्यां नमो नमः। तथा च श्रीकृष्ण परब्रह्म परमात्मने नमो नमः। तथा च अष्टमहिषी सहिताय नमः राधाकृष्णाभ्यां नमो नमः ओम रुक्मिण्यै नमः ओम जाम्बवत्यै नमः ओम सत्यभामायै नमः ओम मित्रविन्दायै नमः ओम लक्ष्मणायै नमः ओम भद्रायै नमः ओम नाग्नजित्यै नमः तथा च नाग्नजित्यै नमः ओम कालिन्द्यै नमः। एतानि सुजार्थे गन्धाक्षाणि समर्पयामि अष्टमहिष्यै नमो नमः। एतानि सुजार्थे गन्धाक्षाणि समर्पयामि नानाविधानि विधानि फलभूषान् समर्पयामि। तथा च मध्ये राधाकृष्णाभ्यां नमो नमः। कृष्णस्त्वदीयपदपङ्कजपञ्जरान्ते अद्यैव मे विशतु मानस राजहंस प्राणप्रयाणसमये कफवातपित्तैर्कण्ठावरोधनविधौ स्मरणं कुतस्ते ॐ मानुषलीलाधारिणे नमः ॐ पुरुषोत्तमाय नमो नमः। आवाहनं समर्पयामि आसनं समर्पयामि पादयोपाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि पुनराचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि गङ्गाजलं समर्पयामि नानाविधान्नविधानि फलभूषान् समर्पयामि नानापरिमलद्रव्याणि समर्पयामि वस्त्रं समर्पयामि उपवस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं समर्पयामि तथा च विविध पुष्पाणि समर्पयामि पुष्पमालां समर्पयामि तथा च सुगन्धितैलं समर्पयामि सुगन्धिद्रव्यं समर्पयामि नानाविधान्नविधानि फलभूषान् समर्पयामि ऋतुफलादीनि समर्पयामि नैवेद्यान्ते आचमनीं जलं समर्पयामि ताम्बूलं पूगीफलं दक्षिणाद्रव्यं समर्पयामि धूपम् आघ्रापयामि दीपं दर्शयामि नमस्करोमि दधिस्नानं दुग्धस्नानं घृतस्नानं मधुस्नानं शर्करास्नानं समर्पयामि नमस्करोमि। ओम लक्ष्मीनारायणाभ्यां नमो नमः राधाकृष्णाभ्यां नमो नमः। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुवेक्षणं शारवक्षस्थलकौस्तुभाश्रियं नमामि विष्णु शिरसा चतुर्भुजं बर्हापीडं नटवरवपो कर्णयो कर्णिकारां बिभ्रद्भाषां कनककपिशं वैजयन्तीं च मालां रन्ध्रान्मेणुरधरसुदया पूरयन् गोपवृन्दै वृन्दारण्यं सपदरमणं प्राविशत् गीतकीर्ति यो ब्रह्माणं विदधातु पूर्वं यो वै वेदां स प्रणोति तस्मै तं मदेवात्मा बुद्धिप्रकाशां मुमुक्षुर्वै शरणमहं प्रपद्ये निखिलभुवननाथं शाश्वतं सुप्रसन्नां ततिविमलविशुद्धां निर्गुणं भावपुष्पैः सुखमुदितसमस्तं पूजयाम्यत्मभावां विशतु हृदयपद्मे सर्वसाक्षी चिदात्मा जन्माद्यस्य यतोऽन्ययादितरतः चार्थेषु विज्ञास्वराट्तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरया तेजो वारि मृदां यथा विनिमयो यत्र त्रिसर्गोऽस्मिषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। फुल्लेन्दीवरकान्तिमिन्दुवदनं वरावतं सम्प्रियां श्रीमत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्गावृतां गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषां भजे। श्रीकृष्ण कृष्ण सख वृष्णि सभामन ध्रुग राजन्यवंशतः नो अपवर्गवीर्या गोविन्द गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। कान्ति सीतामृशति निन्दित शारदेन्दुर्यत्रैकतो विलसितामसिताङ्गशोभां वृन्दावनेऽपि कृतया मुनगाङ्गसङ्गं राधा मुकुन्दयुगलं तदां नमामि। पृष्ठे ब्रह्मदमन्दमन्दरगिरिग्रावाय कण्डूयना निद्रालोकमठाकृते भगवता श्वासानिलापान्तु वा यत्संस्कारकलानुवर्तनवशां वेलानिवेनां वशां यातायातमथन्द्रितं जलनिधिर्नाद्यापि विश्राम्यते। ॐ नमो भगवते वासुदेवाय नमः। लक्ष्मीनारायणाभ्यां नमो नमः। पुराणपुरुषोत्तमाय नमः। तदा पुरुषोत्तममाशाधिष्ठातृदेवताभ्यां नमो नमः। राधाकृष्णाभ्यां नमः। अर्पण करो। अनेन पूजनाखेन कर्मणा नानापरिमलद्रव्याणि नैवेद्यानि निवेदयामि। आवाहितासु प्रजासु प्रसन्ना वरदा भव। ॐ नमो भगवते वासुदेवाय नमो नमः। तथा च पुस्तकी वाङ्मयावतार शङ्खस्थ माधवाय नमः। शङ्खघण्टको पूजा गर्नु। शङ्खस्थ माधवाय नमः। घण्टस्थ गरुडाय नमः। आगमनार्थं तु देवानां गमनार्थं तु राक्षसान् कुरुशङ्ख महानाद देवतार्चन सन्निधौ। आगमनार्थं तु देवानां गमनार्थं तु राक्षसान् कुरुघण्ट महानाद देवतार्चन सन्निधौ। शङ्खस्थ माधवाय नमः। घण्टस्थ गरुडाय नमः। एतानि च रुद्रार्थे गन्धाक्षराणि समर्पयामि। अनेन पूजनाखेन कर्मणा शङ्खघण्टस्थ देवता प्रियतान्ना मम। तथा च तिल लिएर पुस्तकको पूजा गर्नको लागि आउनुहोला। पुस्तके वाङ्मया धुनु ल्याऊ, तिनवटा धुनु ल्याउनुहोस्। ॐ पुस्तके वाङ्मयावताराय नमो नमः। पुस्तके सरस्वती नमो नमः। ॐ सरस्वती मया दिशा वीणा पुस्तकधारिणीं हंसवान समायुक्तं विद्यादान करोतु मे। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहिनी पञ्चमं जगन्माता षष्ठं भागीश्वरी तथा सप्तमं चौकुमारी चाष्टं वरदायिनी नवमं बुद्धियात्री च दशमं भुवनेश्वरी एकादशं चन्द्रघण्टा द्वादशं वरदायिनी द्वादशैतानि नमानि त्रिसन्ध्यां पठन्नरा जीवाग्रे वसैत स ब्रह्मरूपा सरस्वतीं सरस्वती नमः शारदायै नमः वाग्वादिन्यै नमो नमः। ॐ परा पश्यन्ति मध्यमा वैखरी स्वरूपिण्यै नमो नमः। ॐ सरस्वत्यै नमो नमः। एतानि सुरार्थे गन्धाक्षराणि समर्पयामि। इदं विष्णुर्बीचक्रमे त्रिधान्ते पदं सम्मणमशभागं सुरेश्वा पुस्तके वाङ्मयावताराय नमः। पुराणपुरुषोत्तमाय नमो नमः। एतानि सुरार्थे गन्धाक्षराणि समर्पयामि। पुरुषोत्तममाशाधिष्ठा देवताभ्यां नमः तथा च राधाकृष्णाभ्यां नमो नमः। पुरुषोत्तममाशाय नमः। एतानि सुरार्थे गन्धाक्षराणि समर्पयामि। नानाविधान्यविधानि फलपुष्पाणि समर्पयामि। नमस्करोमि। नियारसारशिशिरं ससितं त्वदीयं तन्मान्दमान्दमधुरम् असितं त्वदीयां मन्मुग्धमुग्धवदनं सदनं सुखानां लब्धास्तनन्दशशिशूर्ण कदा वदाम्ब मातर्निसर्गशशिशीतलसूक्तिशुक्ले मन्मुग्धमानसमनोहरराजहंसि लावण्यलालसितलोचनलोकलक्ष्मीं द्राक्षामि भारति कदा तव मञ्जुमूर्तिं शुक्लां ब्रह्मविचारसार परमामाद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाडेन्द्रकाभां हस्तस्फाटिकमालिकं विदधतीं पद्मासने संस्थितां वन्दितां परमेश्वरीं भगवतीं बुद्धिप्रदं शारदां या कुन्देन्दुतसारहारधवला या शूरवस्त्रावृता या वीणाम्बरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभृतिभिर्देवैः सदा वन्दिता श्यामां पातु सरस्वती भगवती निःशेषजाड्यापहां वाग्वादिन्यै नमो नमः। ॐ पुस्तके वाङ्मयावताराय नमो नमः। अनेन पूजनाख्येन कर्मणा पुस्तकाधिष्ठातृदेवी सरस्वती प्रीयतां नमः। निर्विघ्नमस्तु आवाहितासु प्रतिशा सुप्रसन्ना वरदा भव। तथा च आरार्तिक्यम् यो प्रसादीको धुनो राखौँ आरतीमा पूजन सुरु। आरती ठिक्क पारौँ, सबै कुरा गरौँ, प्रसादीको धुन पनि राखौँ। आराधीमा एउटा राख्नु। ल अब आरती तयारी गर्नुभयो, पूजा गरौँ। हरे ओम अग्निर्ज्योतिर्ज्योतिरग्नि स्वाहा सूर्यो ज्योतिर्ज्योति सूर्य स्वाहा अग्निर्वर्चो ज्योतिर्वर्च स्वाहा सूर्यो वर्षो ज्योतिर्वर्ष स्वाहा ज्योति सूर्य सूर्यो ज्योति स्वाहा इदगुं हवि प्रजाननं मे अस्तु दश वीरगुं सर्वगणगुं स्वसय आत्मा शनि प्रजा शनि पशु शनि लोक शन्यं भय शनि अग्निं प्रजां बहुलं मे करोत्वन्नं पयोरित्वस्मासु दत्तां कदली गर्भसम्भूतं घनसारमनोहरं आराधिकवयं कुर्मः पश्यमे मरदो हवा कर्पूरगौरं करुणावतारां संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ जय गणेश जय गणेश माता गौरी पार्वती पिता महादेवा माता गौरी पार्वती पिता महादेवा एकदन्त दयावन्त चारभुजाधारी एकदन्त दयावन्त चारभुजाधारी माथे पर तिलक शोभे मुझ की सवारी माथे पर तिलक शोभे मुझ की सवारी पान चढ़ी फूल चढ़ी और चढ़ी मेवा पान चढ़ी फूल चढ़ी और चढ़ी मेवा लड्डुअन का भोग लगे संत करे सेवा लड्डुअन का भोग लगे संत करे सेवा। जय गणेश जय गणेश जय गणेश देवा माता गौरी पार्वती पिता महादेवा माता गौरी पार्वती पिता महादेवा। अंधे को आँख देत कोड़िन को काया अंधे को आँख देत कोड़िन को काया भाजन को पुत्र देत निर्धन को माया भाजन को पुत्र देत निर्धन को माया। शुभ राम शरणाय सफल कीज सेवा शुभ राम शरणाय सफल कीज सेवा सर्व कार्य पूर्ण करो गणपति देवा सर्व कार्य पूर्ण करो गणपति देवा। जय गणेश जय गणेश जय गणेश देवा माता गौरी पार्वती पिता महादेवा गौरी पार्वती पिता महादेवा। ओम जय जगदीश हरे स्वामी जय जगदीश हरे भक्तजनों के संकट दीन जनों के आपद क्षण में दूर करे। ओम जय जगदीश हरे जो ध्यावे फल पावे दुख विनाशे मन का स्वामी दुख विनाशे मन का सुख संपत्ति घर आवे धन संपत्ति घर आवे काष्ठ मिटे तन का। ओम जय जगदीश हरे माता पिता तुम मेरे शरण गौरी सखी। स्वामी शरण गाओ सखी तुम बिना रणदूजा प्रभु बिना रणदूजा आशा करो कि सखी। ओम जय जगदीश हरे तुम पूर्ण परमात्मा तुम अंतर्यामी स्वामी तुम अंतर्यामी पार ब्रह्म परमेश्वर पार ब्रह्म परमेश्वर तुम सबकी स्वामी। ओम जय जगदीश हरे तुम करुणा के सागर तुम पालन करता स्वामी तुम पालन करता मैं सेवक तुम स्वामी मैं मूरख कलगामी कृपा करो भरता। ओम जय जगदीश हरे तुम एका गोचर सबके प्राणपति स्वामी सबके प्राणपति किस विध मिलो दयामय किस विध मिलो दयामय तुमको मैं कुमति। ओम जय जगदीश हरे दीन बंधु दुख हरता तुम्हारा चक मेरे स्वामी तुम्हारा गुर मेरे अपने हाथ उठाओ करुणा आओ द्वार भरा तेरे। ओम जय जगदीश हरे विषय विकार मिटाओ पाप हरो देवा स्वामी पाप हरो देवा राधा भक्ति बढ़ाओ ईश्वर प्रेम बढ़ाओ संतन की सेवा। ओम जय जगदीश हरे जय शिव ओंकारा हर भज शिव ओंकारा ब्रह्मा विष्णु सदा शिव भोलेनाथ महादेवा। ओम शिवाय देव जय अम्बे गौरी मैया जय मंगल मूर्ति मैया जय आनंदकरणी मैया जय संकट हरणी ओम दुर्गे जय दुर्गति हरणी मैया जय रिद्धि सिद्धि करणी तुमको निसदिन ध्यावता दुर्गा जी को सदा दिन सेवकार ब्रह्मा शिवरी। ओम जय अम्बे गौरी जय लक्ष्मी रमणा स्वामी जय लक्ष्मी रमणा सत्यनारायण स्वामी लक्ष्मी नारायण स्वामी जनपातकरण। ओम जय लक्ष्मी रमणा कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितां नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगदिताय नागाननाय श्रुतियाज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। ध्येयः सदा सवितृमण्डलमाद्यवर्ति नारायणा सरसिजा केयूरवान्मकरकुण्डलवान् किरीटी हरिरण्मय वपुदित शङ्खचक्र देवी प्रपन्नार्ति हरि प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वामेश्वरी देवी चराचरस्य। वन्दे देवमुमापतिं सुरगुरु वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्द प्रियं वन्दे भक्तजनाश्रयं च वरदां वन्दे शिवं शङ्करम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धि श्रीमहादेव शम्भो। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं शारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं वंशी विभूषित करान्नवनीरदावात् पीताम्बरादरुणबिम्बफलाधरोषात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। फुल्लेन्दीवरकान्तिन्दुवदनं वरावतं सम्प्रियं श्रीमत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्गावृतं गोविन्दं कलवेणुनादन परं दिव्याङ्गभूषां भजे। यो ब्रह्माणं विदधातु पूर्वं यो वै वेदां स प्रणोति तस्मै तं मदेवात्मा बुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। निखिलभुवननाथं शाश्वतं सुप्रसन्नं त्वतिविमलविशुद्धं।